ओम श्री गणेशाय नमः। अथ श्री हनुमत कवचं गन्धमादनशैलस्य पुण्यस्योपरि संस्थितं सुखासीनं ब्रह्मपुत्रं वसिष्ठमिष्टुमिच्छति। वालखिल्यादयो देवा सदेवो घामहर्षयः आभ्यागम्य वसिष्ठं तं नमस्कृत्य यथाक्रमं पूजिता ऋषयः सर्वे तमूचुः प्रियपूर्वकं हे ब्रह्मण्याचितोऽस्माकं तमेवार्थं शुभप्रदम्। अस्मिन् पूर्वं हनुमते विक्रमं जगदुत्तमं त्वामृते कः समर्थोऽत्र हनुमत कवचं शुभं। विख्यातानि सहस्राणि नामानि विविधानि च कवचं रामचन्द्रो वै अजपत् परमादरात्। एवं ब्रह्मात्मजं ब्रह्मं नेतावत् कथयस्वनः कानि नामानि किं छन्दः को ऋषिः किं च देवता को मन्त्रः केन दिग्बन्धः को विधिः किं फलं शुभं सर्वं कथय मे ब्रह्मन् कवचेन समन्वितम्। इत्युक्तो मुनिवाक्यं तु सावधानेन सर्वतः श्रुत्वा वचो वसिष्ठस्तु विस्मितः परमो ऋषिः। भवन्त एव सर्वज्ञास्त्रिकालज्ञा जगत्त्रये मदनुग्रह एवेष यां ब्रूहि परमर्षयः। एतत् प्रश्नं महापुण्यं रहस्यं परमाद्भुतं कथयामि मुनिश्रेष्ठ तत्पृष्ठोमशेषतः। शृणोद्वं हि यथा पूर्वं सुवस्तरात्। वसिष्ठ उवाच विनियोगः। ओम अस्य श्री हनुमद्दिव्यकवचस्तोत्रमन्त्रस्य अनुष्टुप् छन्दः। श्रीराम ऋषिः हनुमान् देवता आञ्जनेयेति शक्तिः वातात्मजेति दैवतं बीजं श्री हनुमानिति मन्त्रः मर्कटराडिति कीलकं वज्रकायेति कवचं बलवानिति योनिः दष्ट्रायुधेति अस्त्रम्। अथ ध्यानं ध्यायेद् बालदिवाकरद्युतिनिभं देवारिदर्पापहं देवेन्द्र प्रमुखं समस्तयशसं देदीप्यमानं ऋचा सुग्रीवादि समस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतं। प्राच्यां वज्रतनुः पातु आग्नेय्यामग्निना जितः यां यां पात्वञ्जनीपुत्रो शोकघ्नः पिङ्गलेक्षणः नैऋत्यां पातु दैत्यग्नौ वारुण्यामब्धिलङ्घनः वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशः पातु लक्ष्मणशोकघ्नो गमनः सर्वदा महान् ऐशान्यामीशसं पातु यतनेन नान्यथा ऊर्ध्वमूर्धात्मनः पातु अधः पातालसाधकः त्रिशुरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः कर्णो पात्विप्रकरणस्यास्तथाक्षिण्यसंहरः हनुमान् मे हनूपातु नासिकाङ्ग्रमनासिजित चतुर्वक्त्रहरो वक्त्रं पातु दन्तानि सर्वदा शूलदष्ट्राजितः पातु जिह्वायां दैत्यजिह्वः भुजौ भुजायुधः पातु स्कन्धौ मे सन्धिकारकः अङ्गुलिः पातु रामस्य वर्णाङ्गुलीयधारकः नखानखायुधः पातु किङ्किणीभञ्जतस्तनौ वक्षः पात्वश्मवक्षघ्नो महोदर हरोदरं केसरीनन्दनो मध्यं पातु पूर्वं प्रयत्नतः नाभिं पातु सदा पदमं नाभश्च निजशक्तिमान् पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः गुदं रक्तगुदः पातु गुह्यं गुह्यस्त्वलिङ्गकः ऊरो पातु हितस्योरु
भञ्जनो ग्रामसत्वरः स्थूलं जङ्घाख्यसंहारः पातु मे जङ्घयोर्द्वयोः दैत्यानां शीर्षविन्यस्त पादः पात्वनिशम्पदौ यतनेन सर्वकर्माणि मरमज्ञः पातु सर्वदा रक्तरोमाहुमयध्वंसी रोमकोपानि पातु मे अह्निपात्वहितावध्यः रात्रौ रात्रि जयाधिकः सन्ध्यां सन्ध्यानकारिण्यां रामायानीय दत्तवान् संग्रामे तु महामोहान् सर्वदा सर्वतो जयं जले ग्रहहरः पातु वने लङ्कावनान्तकृत स्थले भीमाग्रजः पातु गिरौ गिरिवनेश्वरः संग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमत्कवचं यस्तु पठेद् विद्वान् विचक्षणः तत्फलं पुरतः सर्वं वक्ष्याम्यहं गन्धमादनशैलस्य पुण्यस्योपरि संस्थितं सुखासीनं ब्रह्मपुत्रं वसिष्ठमिष्टुमिच्छति वालखिल्यादयो देवा सदेवो घामहर्षयः आभ्यागम्य वसिष्ठं तं नमस्कृत्य यथाक्रमं पूजिता ऋषयः सर्वे तमूचुः प्रियपूर्वकं हे ब्रह्मण्याचितोऽस्माकं तमेवार्थं शुभप्रदम् अस्मिन् पूर्वं हनुमते विक्रमं जगदुत्तमं त्वामृते कः समर्थोऽत्र हनुमत्कवचं शुभं विख्यातानि सहस्राणि नामानि विविधानि च कवचं रामचन्द्रो वै अजपत् परमादरात् एवं ब्रह्मात्मजं ब्रह्म नेतावत् कथयस्वनः कानि नामानि किं छन्दः को ऋषिः किं च देवता को मन्त्रः केन दिग्बन्धः को विधिः किं फलं शुभं सर्वं कथय मे ब्रह्मन् कवचेन समन्वितम् इत्युक्तो मुनिवाक्यं तु सावधानेन सर्वतः श्रुत्वा वचो वसिष्ठस्तु विस्मितः परमो ऋषिः भवन्त एव सर्वज्ञास्त्रिकालज्ञा जगत्त्रये मदनुग्रह एवेष यां ब्रूहि परमर्षयः एतत् प्रश्नं महापुण्यं रहस्यं परमाद्भुतं कथयामि मुनिश्रेष्ठ तत्पृष्ठोमशेषतः शृणोद्वं हि यथा पूर्वं सुवस्तरात् वसिष्ठ उवाच विनियोगः ओम अस्य श्री हनुमद्दिव्यकवचस्तोत्रमन्त्रस्य अनुष्टुप् छन्दः श्रीराम ऋषिः हनुमान् देवता आञ्जनेयेति शक्तिः वातात्मजेति दैवतं बीजं श्री हनुमानिति मन्त्रः मर्कटराडिति कीलकं वज्रकायेति कवचं बलवानिति योनिः दष्ट्रायुधेति अस्त्रम् अथ ध्यानं ध्यायेद् बालदिवाकरद्युतिनिभं देवारिदर्पापहं देवेन्द्र प्रमुखं समस्तयशसं देदीप्यमानं ऋचा सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतं प्राच्यां वज्रतनुः पातु आग्नेय्यामग्निनाजितः यां यां पात्वञ्जनीपुत्रो शोकघ्नः पिङ्गलेक्षणः नैऋत्यां पातु दैत्यग्नौ वारुण्यामब्धिलङ्घनः वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशः पातु लक्ष्मणशोकघ्नो गमनः सर्वदा महान् ऐशान्यामीश सम्पातु पातु यतनेन नान्यथा ऊर्ध्वमूर्धात्मनः पातु अधः पाताल साधकः त्रिशुरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः कर्णो पात्विप्रकर्णस्यास्
तथाक्षिण्यसंहरः हनुमान् मे हनुपातु नासिकाग्रमनासिजित चतुर्वक्त्रहरो वक्त्रं पातु दन्तानि सर्वदा शूलदष्ट्राजितः पातु जिह्वायां दैत्यजिह्वः भुजौ भुजायुधः पातु स्कन्धौ मे सन्धिकारकः अङ्गुलिः पातु रामस्य वर्णाङ्गुलीयधारकः नखानखायुधः पातु किङ्किणी भञ्जतस्तनौ वक्षः पात्वश्मवक्षघ्नो महोदर हरोदरं केसरी नन्दनो मध्यं पातु पूर्वं प्रयत्नतः नाभिं पातु सदा पदमं नाभश्च निजशक्तिमान् पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः गुदं रक्तगुदः पातु गुह्यं गुह्यस्त्वलिङ्गकः ऊरो पातु हितस्योरु भञ्जनो ग्रामसत्वरः स्थूलं जङ्घाख्यसंहारः पातु मे जङ्घयोर्द्वयोः दैत्यानां शीर्षविन्यस्त पादः पात्वनिशम्पदौ यतनेन सर्वकर्माणि मरमज्ञः पातु सर्वदा रक्तरोमाहुमयध्वंसी रोमकोपानि पातु मे अह्निपात्वहितावध्यः रात्रौ रात्रि जयाधिकः सन्ध्यां सन्ध्यानकारिण्यां रामायानीय दत्तवान् संग्रामे तु महामोहान् सर्वदा सर्वतो जयं जले ग्रहहरः पातु वने लङ्कावनान्तकृत स्थले भीमाग्रजः पातु गिरौ गिरिवनेश्वरः संग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमत्कवचं यस्तु पठेद् विद्वान् विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामि मुनीश्वर गन्धमादनशैलस्य पुण्यस्योपरि संस्थितं सुखासीनं ब्रह्मपुत्रं वसिष्ठमिष्टुमिच्छति वालखिल्यादयो देवा सदेवो घामहर्षयः आभ्यागम्य वसिष्ठं तं नमस्कृत्य यथाक्रमं पूजिता ऋषयः सर्वे तमूचुः प्रियपूर्वकं हे ब्रह्मण्याचितोऽस्माकं तमेवार्थं शुभप्रदम् अस्मिन् पूर्वं हनुमते विक्रमं जगदुत्तमं त्वामृते कः समर्थोऽत्र हनुमत्कवचं शुभं विख्यातानि सहस्राणि नामानि विविधानि च कवचं रामचन्द्रो वै अजपत् परमादरात् एवं ब्रह्मात्मजं ब्रह्म नेतावत् कथयस्व नः कानि नामानि किं छन्दः को ऋषिः किं च देवता को मन्त्रः केन दिग्बन्धः को विधिः किं फलं शुभं सर्वं कथय मे ब्रह्मन् कवचेन समन्वितम् इत्युक्तो मुनिवाक्यं तु सावधानेन सर्वतः श्रुत्वा वचो वसिष्ठस्तु विस्मितः परमो ऋषिः भवन्त एव सर्वज्ञास्त्रिकालज्ञा जगत्त्रये मदनुग्रह एवेष यां ब्रूहि परमर्षयः एतत् प्रश्नं महापुण्यं रहस्यं परमाद्भुतं कथयामि मुनिश्रेष्ठ तत्पृष्ठोमशेषतः शृणुध्वं हि यथा पूर्वं सुवस्तरात् वसिष्ठ उवाच विनियोगः ओम अस्य श्री हनुमद्दिव्यकवचस्तोत्रमन्त्रस्य अनुष्टुप् छन्दः श्रीराम ऋषिः हनुमान् देवता आञ्जनेयेति शक्तिः वातात्मजेति दैवतं बीजं श्री हनुमानिति मन्त्रः मर्कटराडिति कीलकं वज्रकायेति कवचं बलवानिति योनिः दष्ट्रायुधेति अस्त्रम् अथ ध्यानं ध्यायेद् बालदिवाकरद्युतिनिभं देवारिदर्पापहं देवेन्द्र प्रमुखं समस्तयशसं
देदीप्यमानं रुचा सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतं प्राच्यां वज्रतनुः पातु आग्नेय्यामग्निनाजितः यां यां पात्वञ्जनीपुत्रो शोकघ्नः पिङ्गलेक्षणः नैऋत्यां पातु दैत्यग्नौ वारुण्यामब्धिलङ्घनः वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशः पातु लक्ष्मणशोकघ्नो गमनः सर्वदा महान् ऐशान्यामीश सम्पातु पातु यतनेन नान्यथा ऊर्ध्वमूर्धात्मनः पातु अधः पातालसाधकः त्रिशुरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः कर्णोपात्विप्रकरणस्यास्तथाक्षिण्यसंहरः हनुमान् मे हनूपातु नासिकाङ्ग्रमनासिजित चतुर्वक्त्रहरो वक्त्रं पातु दन्तानि सर्वदा शूलदष्ट्राजितः पातु जिह्वायां दैत्यजिह्वः भुजौ भुजायुधः पातु स्कन्धौ मे सन्धिकारकः अङ्गुलिः पातु रामस्य वर्णाङ्गुलीयधारकः नखा नखायुधः पातु किङ्किनी भञ्जतस्तनौ वक्षः पात्वश्मवक्षघ्नो महोदर हरोदरं केसरी नन्दनो मध्यं पातु पूर्वं प्रयत्नतः नाभिं पातु सदा पदमं नाभश्च निजशक्तिमान् पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः गुदं रक्तगुदः पातु गुह्यं गुह्यस्त्वलिङ्गकः ऊरो पातु हितस्योरु भञ्जनो ग्रामसत्वरः स्थूलं जङ्घाख्यसंहारः पातु मे जङ्घयोर्द्वयोः दैत्यानां शीर्षविन्यस्त पादः पात्वनिशम्पदौ यतनेन सर्वकर्माणि मरमज्ञः पातु सर्वदा रक्तरोमाहुमयध्वंसी रोमकोपानि पातु मे अह्निपात्वहितावध्यः रात्रौ रात्रि जयाधिकः सन्ध्यां सन्ध्यानकारिण्यां रामायानीय दत्तवान् संग्रामे तु महामोहान् सर्वदा सर्वतो जयं जले ग्रहहरः पातु वने लङ्कावनान्तकृत स्थले भीमाग्रजः पातु गिरौ गिरिवनेश्वरः संग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमत्कवचं यस्तु पठेद्विद्वान् विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामि मुनीश्वर गन्धमादनशैलस्य पुण्यस्योपरि संस्थितं सुखासीनं ब्रह्मपुत्रं वसिष्ठमिष्टुमिच्छति वालखिल्यादयो देवा सदेवो घामहर्षयः आभ्यागम्य वसिष्ठं तं नमस्कृत्य यथाक्रमं पूजिता ऋषयः सर्वे तमूचुः प्रियपूर्वकं हे ब्रह्मण्याचितोऽस्माकं तमेवार्थं शुभप्रदम् अस्मिन् पूर्वं हनुमते विक्रमं जगदुत्तमं त्वामृते कः समर्थोऽत्र हनुमत्कवचं शुभं विख्यातानि सहस्राणि नामानि विविधानि च कवचं रामचन्द्रो वै अजपत् परमादरात् एवं ब्रह्मात्मजं ब्रह्म नेतावत् कथयस्व नः कानि नामानि किं छन्दः को ऋषिः किं च देवता को मन्त्रः केन दिग्बन्धः को विधिः किं फलं शुभं सर्वं कथय मे ब्रह्मन् कवचेन समन्वितम् इत्युक्तो मुनिवाक्यं तु सावधानेन सर्वतः श्रुत्वा वचो वसिष्ठस्तु विस्मितः परमो ऋषिः भवन्त एव सर्वज्ञास्त्रिकालज्ञा जगत्त्रये मदनुग्रह एवेष
यां ब्रूहि परमर्षयः एतत् प्रश्नं महापुण्यं रहस्यं परमाद्भुतं कथयामि मुनिश्रेष्ठ तत्पृष्ठोमशेषतः शृणुध्वं हि यथा पूर्वं सुवस्तरात् वसिष्ठ उवाच विनियोगः ओम अस्य श्री हनुमद्दिव्य कवच स्तोत्र मंत्रस्य अनुष्टुप छंदः श्रीराम ऋषिः हनुमान देवता आंजनेयेति शक्तिः वातात्मजेति दैवतं बीजं श्री हनुमानिति मंत्रः मर्कटराडिति कीलकं वज्रकायेति कवचं बलवानिति योनिः दष्ट्रायुधेति अस्त्रम् अथ ध्यानं ध्यायेद्बालदिवाकरद्युतिनिभं देवारिदर्पापहं देवेन्द्रप्रमुखं समस्तयशसं देदीप्यमानं ऋचा सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतं प्राच्यां वज्रतनुः पातु आग्नेयामग्निना जितः यां यां पात्वञ्जनीपुत्रो शोकघ्नः पिङ्गलेक्षणः नैऋत्यां पातु दैत्यग्नौ वारुण्यामब्धिलङ्घनः वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशः पातु लक्ष्मणशोकघ्नो गमनः सर्वदा महान् ऐशान्यामीश पातु यतनेन नान्यथा ऊर्ध्वमूर्धात्मनः पातु अधः पाताल साधकः त्रिशुरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः कर्णो पात्विप्रकरणस्यास् तथाक्षिण्यसंहरः हनुमान् मे हनु पातु नासिकाङ्ग्रमनासिजित चतुर्वक्त्रहरो वक्त्रं पातु दन्तानि सर्वदा शूलदष्ट्राजितः पातु जिह्वायां दैत्यजिह्वः भुजौ भुजायुधः पातु स्कन्धौ मे सन्धिकारकः अङ्गुलिः पातु रामस्य वर्णाङ्गुलीयधारकः नखायुधः पातु किङ्किनी भञ्जतस्तनौ वक्षः पात्वश्मवक्षघ्नो महोदर हरोदरं केसरी नंदनो मध्यम पातु पूर्वं प्रयत्नतः नाभिं पातु सदा पदमं नाभश्च निजशक्तिमान् पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः गुदं रक्तगुदः पातु गुह्यं गुह्यस्त्वलिङ्गकः ऊरो पातु हितस्योरु भञ्जनो ग्रामसत्वरः स्थूलं जङ्घाख्यसंहारः पातु मे जङ्घयोर्द्वयोः दैत्यानां शीर्षविन्यस्त पादः पात्वनिशम्पदौ यतनेन सर्वकर्माणि मरमज्ञः पातु सर्वदा रक्तरोमाहुमयध्वंसी रोमकोपानि पातु मे अह्निपात्वहितावध्यः रात्रौ रात्रि जयाधिकः संध्यां संध्यानकारिण्यां रामायानीय दत्तवान् संग्रामे तु महामोहान् सर्वदा सर्वतो जयं जले ग्रहहरः पातु वने लङ्कावनान्तकृत स्थले भीमाग्रजः पातु गिरौ गिरिवनेश्वरः संग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमत्कवचं यस्तु पठेद् विद्वान् विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामि मुनीश्वर गन्धमादनशैलस्य पुण्यस्योपरि संस्थितं सुखासीनं ब्रह्मपुत्रं वसिष्ठमिष्टुमिच्छति वालखिल्यादयो देवा सदेवो घामहर्षयः आभ्यागम्य वसिष्ठं तं नमस्कृत्य यथाक्रमं पूजिता ऋषयः सर्वे तमूचुः प्रियपूर्वकं हे ब्रह्मण्याचितोऽस्माकं तमेवार्थं शुभप्रदम् अस्मिन् पूर्वं हनुमते
विक्रमं जगदुत्तमं त्वामृते कः समर्थोऽत्र हनुमत कवचं शुभं विख्यातानि सहस्राणि नामानि विविधानि च कवचं रामचन्द्रो वै अजपत् परमादरात् एवं ब्रह्मात्मजं ब्रह्म नेतावत् कथयस्व नः कानि नामानि किं छन्दः को ऋषिः किं च देवता को मन्त्रः केन दिग्बन्धः को विधिः किं फलं शुभं सर्वं कथय मे ब्रह्मन् कवचेन समन्वितम् इत्युक्तो मुनिवाक्यं तु सावधानेन सर्वतः श्रुत्वा वचो वसिष्ठस्तु विस्मितः परमो ऋषिः भवन्त एव सर्वज्ञास्त्रिकालज्ञा जगत्त्रये मदनुग्रह एवेष यां ब्रूहि परमर्षयः एतत् प्रश्नं महापुण्यं रहस्यं परमाद्भुतं कथयामि मुनिश्रेष्ठ तत्पृष्ठोमशेषतः शृणुध्वं हि यथा पूर्वं सुवस्तरात् वसिष्ठ उवाच विनियोगः ओम अस्य श्री हनुमद्दिव्य कवच स्तोत्र मंत्रस्य अनुष्टुप छंदः श्रीराम ऋषिः हनुमान देवता आंजनेयेति शक्तिः वातात्मजेति दैवतं बीजं श्री हनुमानिति मंत्रः मर्कटराडिति कीलकं वज्रकायेति कवचं बलवानिति योनिः दष्ट्रायुधेति अस्त्रम् अथ ध्यानं ध्यायेद् बालदिवाकरद्युतिनिभं देवारिदर्पापहं देवेन्द्र प्रमुखं समस्तयशसं देदीप्यमानं ऋचा सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतं प्राच्यां वज्रतनुः पातु आग्नेयामग्निना जितः यां यां पात्वञ्जनीपुत्रो शोकघ्नः पिङ्गलेक्षणः नैऋत्यां पातु दैत्यग्नौ वारुण्यामब्धिलङ्घनः वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशः पातु लक्ष्मणशोकघ्नो गमनः सर्वदा महान् ऐशान्यामीश सम्पातु पातु यतनेन नान्यथा ऊर्ध्वमूर्धात्मनः पातु अधः पाताल साधकः त्रिशुरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः कर्णो पात्विप्रकरणस्यास्तथाक्षिण्यसंहरः हनुमान् मे हनूपातु नासिकाङ्ग्रमनासिजित चतुर्वक्त्रहरो वक्त्रं पातु दन्तानि सर्वदा शूलदष्ट्राजितः पातु जिह्वायां दैत्यजिह्वः भुजौ भुजायुधः पातु स्कन्धौ मे सन्धिकारकः अङ्गुलिः पातु रामस्य वर्णाङ्गुलीयधारकः नखायुधः पातु किङ्किनी भञ्जतस्तनौ वक्षः पात्वश्मवक्षघ्नो महोदर हरोदरं केसरी नंदनो मध्यम पातु पूर्वं प्रयत्नतः नाभिं पातु सदा पदमं नाभश्च निजशक्तिमान् पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः गुदं रक्तगुदः पातु गुह्यं गुह्यस्त्वलिङ्गकः ऊरो पातु हितस्योरु भञ्जनो ग्रामसत्वरः स्थूलं जङ्घाख्यसंहारः पातु मे जङ्घयोर्द्वयोः दैत्यानां शीर्षविन्यस्त पादः पात्वनिशम्पदौ यतनेन सर्वकर्माणि मरमज्ञः पातु सर्वदा रक्तरोमाहुवयध्वंसी रोमकोपानि पातु मे अहनि पात्वहितावध्यः रात्रौ रात्रि जयाधिकः संध्यां संध्यानकारिण्यां रामायानीय दत्तवान् संग्रामे तु महामोहान् सर्वदा सर्वतो जले ग्रहहरः पातु वने लङ्कावनान्तकृतं
स्थले भीमाग्रजः पातु गिरौ गिरिवनेश्वरः संग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमत कवचं यस्तु पठेद् विद्वान् विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामि मुनीश्वर गन्धमादनशैलस्य पुण्यस्योपरि संस्थितं सुखासीनं ब्रह्मपुत्रं वसिष्ठमिष्टुमिच्छति वालखिल्यादयो देवा सदेवो घामहर्षयः आभ्यागम्य वसिष्ठं तं नमस्कृत्य यथाक्रमं पूजिता ऋषयः सर्वे तमूचुः प्रियपूर्वकं हे ब्रह्मण्याचितोऽस्माकं तमेवार्थं शुभप्रदम् अस्मिन् पूर्वं हनुमते विक्रमं जगदुत्तमं त्वामृते कः समर्थोऽत्र हनुमत कवचं शुभं विख्यातानि सहस्राणि नामानि विविधानि च कवचं रामचन्द्रो वै अजपत् परमादरात् एवं ब्रह्मात्मजं ब्रह्म नेतावत् कथयस्वनः कानि नामानि किं छन्दः को ऋषिः किं च देवता को मन्त्रः केन दिग्बन्धः को विधिः किं फलं शुभं सर्वं कथय मे ब्रह्मन् कवचेन समन्वितम् इत्युक्तो मुनिवाक्यं तु सावधानेन सर्वतः श्रुत्वा वचो वसिष्ठस्तु विस्मितः परमो ऋषिः भवन्त एव सर्वज्ञास्त्रिकालज्ञा जगत्त्रये मदनुग्रह एवेष यां ब्रूहि परमर्षयः एतत् प्रश्नं महापुण्यं रहस्यं परमाद्भुतं कथयामि मुनिश्रेष्ठ तत्पृष्ठोमशेषतः शृणोद्वं हि यथा पूर्वं सुवस्तरात् वसिष्ठ उवाच विनियोगः ओम अस्य श्री हनुमद्दिव्य कवच स्तोत्र मंत्रस्य अनुष्टुप छंदः श्रीराम ऋषि हनुमान देवता आंजनेयेति शक्ति वातात्मजेति दैवतं बीजं श्री हनुमानिति मंत्रः मरकटराडिति कीलकं वज्रकायेति कवचं बलवानिति योनिः दष्ट्रायुधेति अस्त्रम् अथ ध्यानं ध्यायेद् बालदिवाकरद्युतिनिभं देवारिदर्पापहं देवेन्द्र प्रमुखं समस्तयशसं देदीप्यमानं ऋचा सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतं प्राच्यां वज्रतनुः पातु आग्नेयामग्निना जितः यां यां पात्वञ्जनीपुत्रो शोकघ्नः पिङ्गलेक्षणः नैऋत्यां पातु दैत्यग्नौ वारुण्यामब्धिलङ्घनः वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशः पातु लक्ष्मणशोकघ्नो गमनः सर्वदा महान् ऐशान्यामीशसं पातु यतनेन नान्यथा ऊर्ध्वमूर्धात्मनः पातु अधः पातालसाधकः त्रिशुरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः कर्णो पात्विप्रकरणस्यास्तथाक्षिण्यसंहरः हनुमान् मे हनूपातु नासिकाङ्ग्रमनासिजित चतुर्वक्त्रहरो वक्त्रं पातु दन्तानि सर्वदा शूलदष्ट्राजितः पातु जिह्वायां दैत्यजिह्वः भुजौ भुजायुधः पातु स्कन्धौ मे सन्धिकारकः अङ्गुलिः पातु रामस्य वर्णाङ्गुलीयधारकः नखानखायुधः पातु किङ्किणीभञ्जतस्तनौ वक्षः पात्वश्मवक्षघ्नो महोदर हरोदरं केसरी नन्दनो मध्यं पातु पूर्वं प्रयत्नतः
नाभिं पातु सदा पदमं नाभश्च निजशक्तिमान् पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः गुदं रक्तगुदः पातु गुह्यं गुह्यस्त्वलिङ्गकः ऊरो पातु हितस्योरु भञ्जनो ग्रामसत्वरः स्थूलं जङ्घाख्यसंहारः पातु मे जङ्घयोर्द्वयोः दैत्यानां शीर्षविन्यस्त पादः पात्वनिशम्पदौ यतनेन सर्वकर्माणि मरमज्ञः पातु सर्वदा रक्तरोमाहुमयध्वंसी रोमकोपानि पातु मे अह्निपात्वहितावध्यः रात्रौ रात्रि जयाधिकः सन्ध्यां सन्ध्यानकारिण्यां रामायानीय दत्तवान् संग्रामे तु महामोहान् सर्वदा सर्वतो जय जले ग्रहहरः पातु वने लङ्कावनान्तकृत स्थले भीमाग्रजः पातु गिरौ गिरिवनेश्वरः संग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमत्कवचं यस्तु पठेद् विद्वान् विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामि मुनीश्वर गन्धमादनशैलस्य पुण्यस्योपरि संस्थितं सुखासीनं ब्रह्मपुत्रं वसिष्ठमिष्टुमिच्छति वालखिल्यादयो देवा सदेवो घामहर्षयः आभ्यागम्य वसिष्ठं तं नमस्कृत्य यथाक्रमं पूजिता ऋषयः सर्वे तमूचुः प्रियपूर्वकं हे ब्रह्मण्याचितोऽस्माकं तमेवार्थं शुभप्रदम् अस्मिन् पूर्वं हनुमते विक्रमं जगदुत्तमं त्वामृते कः समर्थोऽत्र हनुमत्कवचं शुभं विख्यातानि सहस्राणि नामानि विविधानि च कवचं रामचन्द्रो वै अजपत् परमादरात् एवं ब्रह्मात्मजं ब्रह्म नेतावत् कथयस्वनः कानि नामानि किं छन्दः को ऋषिः किं च देवता को मन्त्रः केन दिग्बन्धः को विधिः किं फलं शुभं सर्वं कथय मे ब्रह्मन् कवचेन समन्वितम् इत्युक्तो मुनिवाक्यं तु सावधानेन सर्वतः श्रुत्वा वचो वसिष्ठस्तु विस्मितः परमो ऋषिः भवन्त एव सर्वज्ञास्त्रिकालज्ञा जगत्त्रये मदनुग्रह एवेष यां ब्रूहि परमर्षयः एतत् प्रश्नं महापुण्यं रहस्यं परमाद्भुतं कथयामि मुनिश्रेष्ठ तत्पृष्ठोमशेषतः शृणुध्वं हि यथा पूर्वं सुवस्तरात् वसिष्ठ उवाच विनियोगः ओम अस्य श्री हनुमद्दिव्यकवचस्तोत्रमन्त्रस्य अनुष्टुप् छन्दः श्रीराम ऋषिः हनुमान् देवता आञ्जनेयेति शक्तिः वातात्मजेति दैवतं बीजं श्री हनुमानिति मन्त्रः मर्कटराडिति कीलकं वज्रकायेति कवचं बलवानिति योनिः दष्ट्रायुधेति अस्त्रम् अथ ध्यानं ध्यायेद् बालदिवाकरद्युतिनिभं देवारिदर्पापहं देवेन्द्र प्रमुखं समस्तयशसं देदीप्यमानं ऋचा सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतं प्राच्यां वज्रतनुः पातु आग्नेय्यामग्निना जितः यां यां पात्वञ्जनीपुत्रो शोकघ्नः पिङ्गले क्षणः नैऋत्यां पातु दैत्यग्नौ वारुण्यामब्धिलङ्घनः वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशः पातु लक्ष्मणशोकघ्नो गमनः सर्वदा महान्
एषान्यामीश सम्पातु पातु यतनेन नान्यथा ऊर्ध्वमूर्धात्मनः पातु अधः पाताल साधकः त्रिशुरोग्नः शिरः पातु भालं भालेक्षणः प्रभुः कर्णो पात्विप्रकरणस्यास्तथाक्षिण्यसंहरः हनुमान् मे हनूपातु नासिकाङ्ग्रमनासिजित चतुर्वक्त्रहरो वक्त्रं पातु दन्तानि सर्वदा शूलदष्ट्राजितः पातु जिह्वायां दैत्यजिह्वः भुजौ भुजायुधः पातु स्कन्धौ मे सन्धिकारकः अङ्गुलिः पातु रामस्य वर्णाङ्गुलीयधारकः नखानखायुधः पातु किङ्किनी भञ्जतस्तनौ वक्षः पात्वश्मवक्षघ्नो महोदर हरोदरं केसरी नन्दनो मध्यं पातु पूर्वं प्रयत्नतः नाभिं पातु सदा पदमं नाभश्च निजशक्तिमान् पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः गुदं रक्तगुदः पातु गुह्यं गुह्यस्त्वलिङ्गकः ऊरो पातु हितस्योरु भञ्जनो ग्रामसत्वरः स्थूलं जङ्घाख्यसंहारः पातु मे जङ्घयोर्द्वयोः दैत्यानां शीर्षविन्यस्त पादः पात्वनिशम्पदौ यतनेन सर्वकर्माणि मरमज्ञः पातु सर्वदा रक्तरोमाहुवयध्वंसी रोमकोपानि पातु मे अह्निपात्वहितावध्यः रात्रौ रात्रि जयाधिकः सन्ध्यां सन्ध्यानकारिण्यां रामायानीय दत्तवान् संग्रामे तु महामोहान् सर्वदा सर्वतो जयं जले ग्रहहरः पातु वने लङ्कावनान्तकृत स्थले भीमाग्रजः पातु गिरौ गिरिवनेश्वरः संग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमत्कवचं यस्तु पठेद् विद्वान् विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामि मुनीश्वर गन्धमादनशैलस्य पुण्यस्योपरि संस्थितं सुखासीनं ब्रह्मपुत्रं वसिष्ठमिष्टुमिच्छति वालखिल्यादयो देवा सदेवो घामहर्षयः आभ्यागम्य वसिष्ठं तं नमस्कृत्य यथाक्रमं पूजिता ऋषयः सर्वे तमूचुः प्रियपूर्वकं हे ब्रह्मण्याचितोऽस्माकं तमेवार्थं शुभप्रदम् अस्मिन् पूर्वं हनुमते विक्रमं जगदुत्तमं त्वामृते कः समर्थोऽत्र हनुमत्कवचं शुभं विख्यातानि सहस्राणि नामानि विविधानि च कवचं रामचन्द्रो वै अजपत् परमादरात् एवं ब्रह्मात्मजं ब्रह्म नेतावत् कथयस्वनः कानि नामानि किं छन्दः को ऋषिः किं च देवता को मन्त्रः केन दिग्बन्धः को विधिः किं फलं शुभं सर्वं कथय मे ब्रह्मन् कवचेन समन्वितम् इत्युक्तो मुनिवाक्यं तु सावधानेन सर्वतः श्रुत्वा वचो वसिष्ठस्तु विस्मितः परमो ऋषिः भवन्त एव सर्वज्ञास्त्रिकालज्ञा जगत्त्रये मदनुग्रह एवेष यां ब्रूहि परमर्षयः एतत् प्रश्नं महापुण्यं रहस्यं परमाद्भुतं कथयामि मुनिश्रेष्ठ तत्पृष्ठोमशेषतः शृणुध्वं हि यथा पूर्वं सुवस्तरात् वसिष्ठ उवाच विनियोगः ओम अस्य श्री हनुमद्दिव्यकवचस्तोत्रमन्त्रस्य अनुष्टुप् छन्दः श्रीराम ऋषिः हनुमान् देवता आञ्जनेयेति शक्तिः वातात्मजेति दैवतं बीजं श्री हनुमानिति मन्त्रः मर्कटराडिति कीलकं
वज्रकायेति कवचं बलवानिति योनिः दष्ट्रायुधेति अस्त्रम् अथ ध्यानं ध्यायेद् बालदिवाकरद्युतिनिभं देवारिदर्पापहं देवेन्द्र प्रमुखं समस्तयशसं देदीप्यमानं ऋचा सुग्रीवादि समस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतं प्राच्यां वज्रतनुः पातु आग्नेय्यामग्निनाजितः यां यां पात्वञ्जनीपुत्रो शोकघ्नः पिङ्गलेक्षणः नैऋत्यां पातु दैत्यग्नौ वारुण्यामब्धिलङ्घनः वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशः पातु लक्ष्मणशोकघ्नो गमनः सर्वदा महान् ऐशान्यामीशसं पातु यतनेन नान्यथा ऊर्ध्वमूर्धात्मनः पातु अधः पातालसाधकः त्रिशुरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः कर्णो पात्विप्रकरणस्यास्तथाक्षिण्यसंहरः हनुमान् मे हनूपातु नासिकाङ्ग्रमनासिजित चतुर्वक्त्रहरो वक्त्रं पातु दन्तानि सर्वदा शूलदष्ट्राजितः पातु जिह्वायां दैत्यजिह्वः भुजौ भुजायुधः पातु स्कन्धौ मे सन्धिकारकः अङ्गुलिः पातु रामस्य वर्णाङ्गुलीयधारकः नखानखायुधः पातु किङ्किनी भञ्जतस्तनौ वक्षः पात्वश्मवक्षघ्नो महोदर हरोदरं केसरी नन्दनो मध्यं पातु पूर्वं प्रयत्नतः नाभिं पातु सदा पदमं नाभश्च निजशक्तिमान् पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः गुदं रक्तगुदः पातु गुह्यं गुह्यस्त्वलिङ्गकः ऊरो पातु हितस्योरु भञ्जनो ग्रामसत्वरः स्थूलं जङ्घाख्यसंहारः पातु मे जङ्घयोर्द्वयोः दैत्यानां शीर्षविन्यस्त पादः पात्वनिशम्पदौ यतनेन सर्वकर्माणि मरमज्ञः पातु सर्वदा रक्तरोमाहुवयध्वंसी रोमकोपानि पातु मे अह्निपात्वहितावध्यः रात्रौ रात्रि जयाधिकः सन्ध्यां सन्ध्यानकारिण्यां रामायानीय दत्तवान् संग्रामे तु महामोहान् सर्वदा सर्वतो जयं जले ग्रहहरः पातु वने लङ्कावनान्तकृत स्थले भीमाग्रजः पातु गिरौ गिरिवनेश्वरः संग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमत्कवचं यस्तु पठेद्विद्वान् विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामि मुनीश्वर गन्धमादनशैलस्य पुण्यस्योपरि संस्थितं सुखासीनं ब्रह्मपुत्रं वसिष्ठमिष्टुमिच्छति वालखिल्यादयो देवा सदेवो घामहर्षयः आभ्यागम्य वसिष्ठं तं नमस्कृत्य यथाक्रमं पूजिता ऋषयः सर्वे तमूचुः प्रियपूर्वकं हे ब्रह्मण्याचितोऽस्माकं तमेवार्थं शुभप्रदम् अस्मिन् पूर्वं हनुमते विक्रमं जगदुत्तमं त्वामृते कः समर्थोऽत्र हनुमत्कवचं शुभं विख्यातानि सहस्राणि नामानि विविधानि च कवचं रामचन्द्रो वै अजपत्परमादरात् एवं ब्रह्मात्मजं ब्रह्म नेतावत् कथयस्व नः कानि नामानि किं छन्दः को ऋषिः किं च देवता को मन्त्रः केन दिग्बन्धः को विधिः किं फलं शुभं सर्वं कथय मे ब्रह्मन् कवचेन समन्वितं
इत्युक्तो मुनिवाक्यं तु सावधानेन सर्वतः श्रुत्वा वचो वसिष्ठस्तु विस्मितः परमो ऋषिः। भवन्त एव सर्वज्ञास्त्रिकालज्ञा जगत्त्रये मदनुग्रह एवेष यां ब्रूहि परमर्षयः। एतत् प्रश्नं महापुण्यं रहस्यं परमाद्भुतं कथयामि मुनिश्रेष्ठ तत्पृष्ठोमशेषतः। शृणुध्वं हि यथा पूर्वं सुवस्तरात्। वसिष्ठ उवाच विनियोगः। ओम अस्य श्री हनुमद्दिव्यकवचस्तोत्रमन्त्रस्य अनुष्टुप् छन्दः। श्रीराम ऋषिः हनुमान् देवता आञ्जनेयेति शक्तिः वातात्मजेति दैवतं बीजं श्री हनुमानिति मन्त्रः। मर्कटराडिति कीलकं वज्रकायेति कवचं बलवानिति योनिः दष्ट्रायुधेति अस्त्रम्। अथ ध्यानं ध्यायेद् बालदिवाकरद्युतिनिभं देवारिदर्पापहं देवेन्द्र प्रमुखं समस्तयशसं देदीप्यमानं ऋचा सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतं। प्राच्यां वज्रतनुः पातु आग्नेय्यामग्निना जितः। यां यां पात्वञ्जनीपुत्रो शोकघ्नः पिङ्गलेक्षणः। नैऋत्यां पातु दैत्यग्नौ वारुण्यामब्धिलङ्घनः। वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशः। पातु लक्ष्मणशोकघ्नो गमनः सर्वदा महान्। ऐशान्यामीशं पातु यतनेन नान्यथा। ऊर्ध्वमूर्धात्मनः पातु अधः पातालसाधकः। त्रिशुरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः। कर्णो पात्विप्रकर्णस्यास्तथाक्षिण्यसंहरः। हनुमान् मे हनूपातु नासिकाङ्ग्रमनासिजित। चतुर्वक्त्रहरो वक्त्रं पातु दन्तानि सर्वदा। शूलदष्ट्राजितः पातु जिह्वायां दैत्यजिह्वः। भुजौ भुजायुधः पातु स्कन्धौ मे सन्धिकारकः। अङ्गुलिः पातु रामस्य वर्णाङ्गुलीयधारकः। नखायुधः पातु किङ्किणीभञ्जतस्तनौ। वक्षः पात्वश्मवक्षघ्नो महोदर हरोदरं। केसरी नंदनो मध्यम पातु पूर्वं प्रयत्नतः। नाभिं पातु सदा पदमं नाभश्च निजशक्तिमान्। पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः। गुदं रक्तगुदः पातु गुह्यं गुह्यस्त्वलिङ्गकः। ऊरो पातु हितस्योरु भञ्जनो ग्रामसत्वरः। स्थूलं जङ्घाख्यसंहारः पातु मे जङ्घयोर्द्वयोः। दैत्यानां शीर्षविन्यस्त पादः पात्वनिशम्पदौ। यतनेन सर्वकर्माणि मरमज्ञः पातु सर्वदा। रक्तरोमाहुमयध्वंसी रोमकोपानि पातु मे। अह्निपात्वहितावध्यः रात्रौ रात्रि जयाधिकः। संध्यां संध्यानकारिण्यां रामायानीय दत्तवान्। संग्रामे तु महामोहान् सर्वदा सर्वतो जयं। जले ग्रहहरः पातु वने लङ्कावनान्तकृत। स्थले भीमाग्रजः पातु गिरौ गिरिवनेश्वरः। संग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः। गृहे मां पातु सर्वत्र कदलीवनमन्दिरः। हनुमत्कवचं यस्तु पठेद् विद्वान् विचक्षणः। तत्फलं पुरतः सर्वं वक्ष्यामि मुनीश्वर। गन्धमादनशैलस्य पुण्यस्योपरि संस्थितं सुखासीनं ब्रह्मपुत्रं वसिष्ठमिष्टुमिच्छति। वालखिल्यादयो देवा सदेवो घामहर्षयः।
आभ्यागम्य वसिष्ठं तं नमस्कृत्य यथाक्रमं पूजिता ऋषयः सर्वे तमूचुः प्रियपूर्वकं हे ब्रह्मण्याचितोऽस्माकं तमेवार्थं शुभप्रदम् अस्मिन् पूर्वं हनुमते विक्रमं जगदुत्तमं त्वामृते कः समर्थोऽत्र हनुमत कवचं शुभं विख्यातानि सहस्राणि नामानि विविधानि च कवचं रामचन्द्रो वै अजपत् परमादरात् एवं ब्रह्मात्मजं ब्रह्म नेतावत् कथयस्व नः कानि नामानि किं छन्दः को ऋषिः किं च देवता को मन्त्रः केन दिग्बन्धः को विधिः किं फलं शुभं सर्वं कथय मे ब्रह्मन् कवचेन समन्वितम् इत्युक्तो मुनिवाक्यं तु सावधानेन सर्वतः श्रुत्वा वचो वसिष्ठस्तु विस्मितः परमो ऋषिः भवन्त एव सर्वज्ञास्त्रिकालज्ञा जगत्त्रये मदनुग्रह एवेष यां ब्रूहि परमर्षयः एतत् प्रश्नं महापुण्यं रहस्यं परमाद्भुतं कथयामि मुनिश्रेष्ठ तत्पृष्ठोमशेषतः शृणुध्वं हि यथा पूर्वं सुवस्तरात् वसिष्ठ उवाच विनियोगः ओम अस्य श्री हनुमद्दिव्य कवच स्तोत्र मंत्रस्य अनुष्टुप छंदः श्रीराम ऋषिः हनुमान देवता आंजनेयेति शक्तिः वातात्मजेति दैवतं बीजं श्री हनुमानिति मंत्रः मर्कटराडिति कीलकं वज्रकायेति कवचं बलवानिति योनिः दष्ट्रायुधेति अस्त्रम् अथ ध्यानं ध्यायेद् बालदिवाकरद्युतिनिभं देवारिदर्पापहं देवेन्द्र प्रमुखं समस्तयशसं देदीप्यमानं ऋचा सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतं प्राच्यां वज्रतनुः पातु आग्नेय्यामग्निना जितः यां यां पात्वञ्जनीपुत्रो शोकघ्नः पिङ्गलेक्षणः नैऋत्यां पातु दैत्यग्नौ वारुण्यामब्धिलङ्घनः वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशः पातु लक्ष्मणशोकघ्नो गमनः सर्वदा महान् ऐशान्यामीश सम्पातु पातु यतनेन नान्यथा ऊर्ध्वमूर्धात्मनः पातु अधः पाताल साधकः त्रिशुरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः कर्णो पात्विप्रकरणस्यास् तथाक्षिण्यसंहरः हनुमान् मे हनूपातु नासिकाङ्ग्रमनासिजित चतुर्वक्त्रहरो वक्त्रं पातु दन्तानि सर्वदा शूलदष्ट्राजितः पातु जिह्वायां दैत्यजिह्वः भुजौ भुजायुधः पातु स्कन्धौ मे सन्धिकारकः अङ्गुलिः पातु रामस्य वर्णाङ्गुलीयधारकः नखा नखायुधः पातु किङ्किनी भञ्जतस्तनौ वक्षः पात्वश्मवक्षघ्नो महोदर हरोदरं केसरी नन्दनो मध्यं पातु पूर्वं प्रयत्नतः नाभिं पातु सदा पदमं नाभश्च निजशक्तिमान् पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः गुदं रक्तगुदः पातु गुह्यं गुह्यस्त्वलिङ्गकः ऊरो पातु हितस्योरु भञ्जनो ग्रामसत्वरः स्थूलं जङ्घाख्यसंहारः पातु मे जङ्घयोर्द्वयोः दैत्यानां शीर्षविन्यस्त पादः पात्वनिशम्पदौ यतनेन सर्वकर्माणि मरमज्ञः पातु सर्वदा रक्तरोमाहुवयध्वंसी रोमकोपानि पातु मे
अह्निपात्वहितावध्यः रात्रौ रात्रि जयाधिकः संध्यां संध्यानकारिण्यां रामायानीय दत्तवान् संग्रामे तु महामोहान् सर्वदा सर्वतो जयं जले ग्रहहरः पातु वने लङ्कावनान्तकृत स्थले भीमाग्रजः पातु गिरौ गिरिवनेश्वरः संग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमत कवचं यस्तु पठेद् विद्वान् विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामि मुनीश्वर गन्धमादनशैलस्य पुण्यस्योपरि संस्थितं सुखासीनं ब्रह्मपुत्रं वसिष्ठमिष्टुमिच्छति वालखिल्यादयो देवा सदेवो घामहर्षयः आभ्यागम्य वसिष्ठं तं नमस्कृत्य यथाक्रमं पूजिता ऋषयः सर्वे तमूचुः प्रियपूर्वकं हे ब्रह्मण्याचितोऽस्माकं तमेवार्थं शुभप्रदम् अस्मिन् पूर्वं हनुमते विक्रमं जगदुत्तमं त्वामृते कः समर्थोऽत्र हनुमत कवचं शुभं विख्यातानि सहस्राणि नामानि विविधानि च कवचं रामचन्द्रो वै अजपत् परमादरात् एवं ब्रह्मात्मजं ब्रह्म नेतावत् कथयस्व नः कानि नामानि किं छन्दः को ऋषिः किं च देवता को मन्त्रः केन दिग्बन्धः को विधिः किं फलं शुभं सर्वं कथय मे ब्रह्मन् कवचेन समन्वितम् इत्युक्तो मुनिवाक्यं तु सावधानेन सर्वतः श्रुत्वा वचो वसिष्ठस्तु विस्मितः परमो ऋषिः भवन्त एव सर्वज्ञास्त्रिकालज्ञा जगत्त्रये मदनुग्रह एवेष यां ब्रूहि परमर्षयः एतत् प्रश्नं महापुण्यं रहस्यं परमाद्भुतं कथयामि मुनिश्रेष्ठ तत्पृष्ठोमशेषतः शृणुध्वं हि यथा पूर्वं सुवस्तरात् वसिष्ठ उवाच विनियोगः ओम अस्य श्री हनुमद्दिव्य कवच स्तोत्र मंत्रस्य अनुष्टुप छंदः श्रीराम ऋषिः हनुमान देवता आंजनेयेति शक्तिः वातात्मजेति दैवतं बीजं श्री हनुमानिति मंत्रः मर्कटराडिति कीलकं वज्रकायेति कवचं बलवानिति योनिः दष्ट्रायुधेति अस्त्रम् अथ ध्यानं ध्यायेद् बालदिवाकरद्युतिनिभं देवारिदर्पापहं देवेन्द्र प्रमुखं समस्तयशसं देदीप्यमानं ऋचा सुग्रीवादिसमस्तवानरयुतं सुव्यक्ततत्त्वप्रियं संरक्तारुणलोचनं पवनजं पीताम्बरालङ्कृतं प्राच्यां वज्रतनुः पातु आग्नेयामग्निना जितः यां यां पात्वञ्जनीपुत्रो शोकघ्नः पिङ्गलेक्षणः नैऋत्यां पातु दैत्यग्नौ वारुण्यामब्धिलङ्घनः वायव्यां वायुजः पातु प्रयत्नेनोत्तरादिशः पातु लक्ष्मणशोकघ्नो गमनः सर्वदा महान् ऐशान्यामीश सम्पातु पातु यतनेन नान्यथा ऊर्ध्वमूर्धात्मनः पातु अधः पाताल साधकः त्रिशुरोघ्नः शिरः पातु भालं भालेक्षणः प्रभुः कर्णो पात्विप्रकरणस्यास्तथाक्षिण्यसंहरः हनुमान् मे हनूपातु नासिकाङ्ग्रमनासिजित चतुर्वक्त्रहरो वक्त्रं पातु दन्तानि सर्वदा शूलदष्ट्राजितः पातु जिह्वायां दैत्यजिह्वः भुजौ भुजायुधः पातु स्कन्धौ मे सन्धिकारकः
अंगुलिः पातु रामस्य वर्णाङ्गुलीयधारकः नखानखायुध पातु किङ्किणी भञ्जतस्तनौ वक्षः पात्वश्मवक्षघ्नो महोदर हरोदरं केसरी नन्दनो मध्यं पातु पूर्वं प्रयत्नतः नाभिं पातु सदा पदमं नाभश्च निजशक्तिमान् पृष्ठं पातु रणे पृष्ठं नादेयः सर्वदा हितः गुदं रक्तगुदः पातु गुह्यं गुह्यस्त्वलिङ्गकः ऊरो पातु हितस्योरु भञ्जनो ग्रामसत्वरः स्थूलं जङ्घाख्यसंहारः पातु मे जङ्घयोर्द्वयोः दैत्यानां शीर्षविन्यस्त पादः पात्वनिशम्पदौ यतनेन सर्वकर्माणि मरमज्ञः पातु सर्वदा रक्तरोमाहुमयध्वंसी रोमकोपानि पातु मे अहनि पात्वहितावध्यः रात्रौ रात्रि जयाधिकः सन्ध्यां सन्ध्यानकारिण्यां रामायानीय दत्तवान् संग्रामे तु महामोहान् सर्वदा सर्वतो जय जले ग्रहहरः पातु वने लङ्कावनान्तकृत स्थले भीमाग्रजः पातु गिरौ गिरिवनेश्वरः संग्रामे बलवान् पातु अग्नौ लङ्काविदाहकः गृहे मां पातु सर्वत्र कदलीवनमन्दिरः हनुमत्कवचं यस्तु पठेद् विद्वान् विचक्षणः तत्फलं पुरतः सर्वं वक्ष्यामि मुनीश्वर।